नमः संस्कृताय। सर्वोदय संस्कृत क्लासेज में मैं विनोद कुमार मिश्र आप सभी का स्वागत करता हूं। आज हम भवभूति विरचित उत्तर रामचरितम के तृतीय अंक, जिसे छाया अंक के नाम से भी जाना जाता है, हम वाचन करेंगे। तो आज हम उत्तर रामचरितम के तृतीय अंक का वाचन करेंगे। सबसे पहले मंगलाचरण देखते हैं। इदं कविभ्यः पूर्वेभ्यो नमो वाकं प्रशास्महे, विन्देम देवतां वाचं मृताम् आत्मनः कलाम्। तृतीयो अंकः ततः प्रविशत नदीद्वयम् एका सखि मुरले किमसि संभ्रान्तेव। मुरला सखितं से प्रेषितास्मि भगवतो अगस्त्यस्य पत्न्या लोपामुद्रया शरद्वरां गोदावरीम् अभिधातुं जनास्येव यथा वधू परित्यागात् प्रभृति। अनिर्भिन्नो गभीरत्वादन्तर्गूढघनव्यथः पुटपाकप्रतीकासो रामस्य करुणो रसः। मुरला तेन च तथा विथेष्ट जनकष्टविनिपात जन्मना प्रकृष्टिता गतेन दीर्घशोकसन्तानेन सम्प्रति अतितरां परिक्षीणो रामभद्रः तमवलोक्य कम्पितमिव कुसुमसमबन्धनं मे हृदयम् अधुना च प्रतिनिवर्तमानेन रामभद्रेण नियतमेव पंचवटीवने वधू सहनिवास विश्रम्भसाक्षिणः प्रदेशा द्रष्टव्याः। तत्र च निसर्गधीरस्य अपि एवं विधायाम् अवस्थायाम् अतिगम्भीर अभोग शोक क्षोभ संवेगात् पदे पदे महाप्रमादानि शोकस्थानानि शङ्कनीयानि रामभद्रस्य तद् भगवती गोदावरी त्वया तत्र भवत्या सावधानया भवितव्यम्। बीचिवातैः सीकरछोदशीतैः आकर्षद्भिः पद्मकिञ्जल्कगन्धान् मोहे मोहे रामभद्रस्य जीवम् स्वैरं स्वैरं प्रेरितैः तर्पयेति स्वैरं स्वैरं प्रेरितैः तर्पयेति। तमसा उचितमेव दाक्षिण्यं स्नेहस्य संजीवनोपायस्तु मौलिक एव रामभद्रस्य आद्य सन्निहिता। मुरला कथमिव तमसा तत्सर्वं श्रूयतां पुरा किल वाल्मीकि तपोवनोपकण्ठात् परित्यज्य निवृत्ते सति लक्ष्मणे सीता देवी प्राप्त प्रसव वेदना अति दुख संवेदात्मानं गंगा प्रवाहे निक्षिप्तवती। तदैव तत्र दारकद्वयं च प्रसूता भगवतीभ्यां पृथ्वी भागीरथीभ्याम् अभ्युत्पन्ना रसातलं च नीता। स्तन्यत्यागात् परेण दारकद्वयं च तस्य प्राचेतस्य महर्षे गंगादेव्याः समर्पितं स्वयं। मुरला सविस्मयम् ईदृशानां विपाकोऽपि जायते परमाद्भुतः यत्रोपकरणी भावम् आयात्येवं विधो जनः। तमसा इदानीं तु सम्बूकवृत्तान्तेन अनेन संभावित जनस्थान आगमनं रामभद्रं सरयूमुखादुत्सृत्य भगवती भागीरथी यदेव भगवत्या लोपामुद्रया स्नेहाद आशंकितं तदेव अभिशंक्य सीता समेता केनचिदिव गृहाचार व्यपदेशेन गोदावरीम् उपागता। मुरला सुष्ठु चिंतितं भगवत्या भागीरथ्या
राजधानी स्थितस्य अस्य खलु तैश्च जगताम् अभुदैकैः कार्यैः व्यापृतस्य रामभद्रस्य नियताश्चित्तविक्षेपाः अव्यग्रस्य पुनरस्य शोकमात्रद्वितीयस्य पञ्चवटीप्रयोसो महान् अनर्थः इति। तत् कथं सीतया रामभद्रो अयमाश्वसनीयः स्यात् तमसा उक्तम्। अत्र भगवत्या भागीरथ्या वत्से देवयजनसम्भवे सीते अद्य खलु आयुष्मतोः कुशलवयोः द्वादशस्य जन्मवत्सरस्य संख्यामङ्गलग्रन्थिः अभिवर्तते। तदात्मनः पुराणश्वशुरमेतावतो मानवस्य राजर्षिवंशस्य प्रसवितारं सवितारम् अपहतं पाप्मानं देवं स्वहस्तावचितैः पुष्पैः उपतिष्ठस्व न त्वाम् अवनिपृष्ठवर्तनीम् अस्मत्प्रभावे वनदेवता अपि द्रक्ष्यन्ति किमतु मर्त्याः इति अहम् अपि अज्ञापिता तमसे त्वयि प्रकृष्टप्रेमयो वधू जानकी अगस्त्यमेवस्याः प्रति अनन्तरी भव इति साहमधुना यथादिष्टम् अन्तिष्ठामि। मुरला अहमपि एतं वृत्तान्तं भगवत्यै लोपामुद्रायै निवेदयामि। रामभद्रो अपि आगत एवैति तर्कयामि। तमसा तदियं गोदावरी हृदान्निर्गत्य परिपाण्डुदुर्बलकपोलसुन्दरं दधति विलोलकबरीकमाननं करुणस्य मूर्तिर्थवा शरीरिणी विरहव्यथेव वनमेति जानकी। मुरला इयं हि सा किशलयमिव बन्धनाद्विप्रलूनं हृदयकमलशोषी दारुणो दीर्घशोकः ग्लपयति परपाण्डुक्षाममस्याः शरीरं शरदिजीवघर्मः केतकी गर्भपत्रम् इति परिक्रम्य निष्क्रान्ते इति शुद्धविष्कम्भकः नेपथ्ये जात ततः प्रविशति पुष्पावच व्यग्रा सकरुणौ सुख्याम् आकर्णयन्ती सीता अहो जानामि प्रियसखी वासन्ती व्याहरतीति। सीता पुनर्नेपथ्ये सीता देव्या स्वकरकलितैः सल्लकी पल्लवाग्रैः अग्रे लोलः करिकलभको यः पुरावर्धितो भूत्। सीता किं तस्य पुनर्नेपथ्ये बद्ध्वा सार्धं पयसि विहरन् सोऽयं मन्येन दर्पात् उद्यामेन दुरदपतिना सन्निपत्याभियुक्ता। सीता ससम्भ्रमं कतिचित् पदानि गत्वा आर्यपुत्र परित्रायस्व मम तं पुत्रकं विचिन्त्य हाधिक तान्येव चिरपरिचितान्यक्षराणि पंचवटी दर्शनेन मां मंदभागिनीम् अनुबध्नन्ति। हा आर्यपुत्र इति मूर्छति प्रविश्य तमसा समाश्वसीः नेपथ्ये विमानराजत्रयोस्थीयताम्। सीता समाश्वस्य ससाध्व सोल्लासम् अहो जलभर भरित मेघ मंथर अस्तनित गंभीर मांसल कुतोन्वेष भारती निर्घोषो व्रियमाण कर्ण विवराम मामपि मंदभागिनीं झटति उत्सुकयति। तमसा सस्मिताश्रम आइवसे
अपरिस्फुटनिक्वाणे कुतस्तेऽपि त्वमीदृशी अस्तनित्नो मयूरीव चकितोत्कण्ठितं स्थिता अस्तनित्नो मयूरीव चकितोत्कण्ठितं स्थिता। सीता भगवती किं भणस्य परिस्फुटेति स्वरसंयोगेन प्रत्यभिजानामि ननु आर्यपुत्रेण एवैतद्व्याहृतं तमसा श्रूयते तपस्यतः किल शूद्रस्य दण्डधारणार्थैः ऐच्छ्वको राजा दण्डकारण्यम् आगत इति। सीता दिष्टया अपरिहीनधर्मः खलु स राजा नेपथ्ये यत्र द्रुमायपि मृगायपि बन्धवो मे यत्र द्रुमायपि मृगायपि बन्धवो मे यानि प्रिया सहचरश्चिरमध्यवात्सम् एतानि तानि बहुकन्दरनिर्झराणि गोदावरी परिसरस्य गिरेः तटानि। सीता दृष्ट्वा दिष्टया कथं प्रभातचन्द्र मंडल आपण्डु परीक्षां दुर्बलेनाकारेण निज सौम्य गंभीर अनुभाव मात्र प्रत्यभिगे एवार्यपुत्रो भवति भगवति तमसे धारय माम इति तमसाम् आश्लिष्य मूर्छति तमसा वश्ये समाश्वसी अनेन पंचवटी दर्शनेन अंतर्लीनस्य दुःखाग्नेः दौद्यामं ज्वलिष्यतः उत्पीड्यधूमस्य मोहः प्रागावृणोति माम्। हा प्रिय जानकी तमसा स्वगतम् इदं तावदाशंकितं गुरुजनेन। सीता समाश्वस्य हा कथमेतत् पुनर्नेपथ्ये हा देवी दण्डकारण्यवास प्रेषक विदेह राजपुत्री इति मूर्छति। सीता हा धिक् मां मंदभागिनी व्याहृतं मीलित नेत्र नीलोत्पलो मूर्छित एव हा कथं धरणी पृष्ठे निरुद्ध निश्वास निसहं विपर्यस्तः भगवति तमसे परित्रायस्व परित्रावस्व जीवया आर्यपुत्रम् इति पादयोः पतति। तमसा त्वमेव ननु कल्याणि संजीवय जगत्पतिं प्रियस्पर्शो हि पाणिः ते तत्रैष निरतो जनः। सीता यद्भवत् तद्भवत् यथा भगवत्याज्ञापयति इतं ससंभ्रमं निष्क्रान्ता ततः प्रवसति भूम्यां निपतितः साश्रया सीतया स्पृश्यमानः साह्लादोच्छ्वासो रामः। सीता किंचित् सहर्षं जाने पुनः प्रत्यागतमिव जीवितं त्रैलोक्यस्य। रामः हन्त भोः किमेतत् आश्चोतनं नु हरिचन्दनपल्लवानां निष्पीडितेन्दुकरकन्दलजोमुसेकः आतप्तजीवित पुनः परितर्पणोऽयं सञ्जीवनौषधिरसो हृदि नु प्रसक्तः। अपि च स्पर्शः पुरा परिचितो नियतं स एव सञ्जीवनश्च मनसः परितोषणश्च संतापजां सपदि यः परिहृत्य मूर्छाम् आनन्दनेन जडतां पुनरातनोति। सीता ससाध्व सकरुणम् उपसृत्य एतावदेवेदानीं मम बहुतरं रामः उपविश्य न खलु वत्सलया देव्या अभिपन्नोऽस्मि। सीता हा धिक् किमित्यार्यपुत्रो मां मार्गिष्यते। रामः भवतु पश्याम। सीता भगवत्तम से
अपसराव तावत् मां प्रेच्छान अभ्यनुज्ञातेन सन्निधानेन राजाधिकं कोपिष्यति तमसा अयवस्ये भागीरथी प्रसादात् वनदेवतानाम् अपि दृश्य संवृत्ता सीता अस्ति खल्वेतत् रामः हा प्रिये जानकी सीता ससाध्वस् गद्गदम् आर्यपुत्र असदृशं खल्वेतदस्य वृत्तान्तस्य शास्त्रं भगवति किमिति वज्रमयी जन्मान्तरेषु अपि पुनरपि अयं संभावित दुर्लभ दर्शनस्य मामयो मन्दभागिनीम् उद्दिश्यैवं वत्सलयस्यैवं वादिनः आर्यपुत्रस्योपरि निरनुक्रोशा भविष्यामि अहमेव एतस्य हृदयं जानामि ममैषः रामः सर्वतोऽवलोक्य सनिर्वेदं हा न किञ्चिदत्र सीता भगवती निष्कारण परित्यागिनो अपि एतस्य दर्शनेन एवं विधेन कीदृशी मे हृदयावस्था तमसा जानामि वश्ये जानामि तटस्थं नैरस्यादपि च खलु संविप्रियवशात् वियोगे दीर्घे अस्मिन् झटिति घटनात् स्तम्भितमिव प्रसन्नं सौजन्यादयित करुणैः गाढकरुणं द्रवीभूतं प्रेम्णा तौ हृदयं अस्मिन् क्षणयुः रामः देवी प्रसादयुमूर्तस्ते स्पर्शः स्नेहार्द्रशीतलः अद्यापि आनन्दयति मां त्वं पुनः क्वासि नन्दिनी सीता एते खलु ते अगाधमान संदर्शितेन स्नेहसंभारा आनन्दिष्यन्दिनः सुधामया आर्यपुत्रस्योल्लापाः जाने प्रयत्नेन निष्कारण परित्यागसलितोऽपि बहुमतो मम जन्मलाभः रामः अथवा कुतः प्रीतमा नूनं संकल्प अभ्यास पाठ उपादान एष भ्रमो रामभद्रस्य नेपथ्ये अहो महान् प्रमादः सीतादेव्या स्वरकलितैः इत्यर्थं पठ्यते रामः सकरुण औत्सुक्यं किं तस्य पुनर्नेपथ्ये बद्ध्वा सार्ध इति उत्तरार्ध पठ्यते सीता का इदानीम् अभियुज्यते रामः क्वासौ दुरात्मा यः प्रियायाः पुत्रं वधूद्वितीयम् अभिभवति इति उत्तिष्ठति प्रविश्य वासन्ती संभ्रांता देव त्वर्यतां सीता हाँ कथं मे प्रियसखी वासन्ती रामः कथं देव्याः प्रियसखी वासन्ती देव त्वर्यताम् इतो जटायुशिखरस्य दक्षिणेन सीतातीर्थेन गोदावरी मौतीर संभावयतु देव्याः पुत्रकं देवः सीता हा तात जटायो शून्यं त्वया विनेदं जनस्थानं रामः अहह हृदयमर्मच्छिदः खल्वमी कथोद्घाता वासन्ती इतो देवः सीता भगवती सत्यमेव वन्देवतापि मां न पश्यति तमसा अयवस्ये सर्वदेवताभ्यः प्रकृष्टम् ऐश्वर्यं मन्दाकिन्याः तत् किमति विशङ्कसे सीता ततो अनुसरावः इति परिक्रामति रामः भगवती गोदावरी नमस्ते वासन्ती निरूप्य देव मोदस्व विजयिना वधूद्वितीयेन देव्याः पुत्रकेण रामः विजयतामायुष्मान् सीता अहो ईदृशो मे पुत्रकः संवृत्तः रामः हा देवी दिष्टया वर्धसे येनोद्रच्छन्नपि
छद विषकिसलय स्निग्धदन्ताङ्करेण व्याकृष्टस्ते सुतनुलवली पल्लवः कर्णमूलात् सोऽयं पुत्रः तौ मधुमुचां वारणानां विजेता यत् कल्याणं वयसि तरुणे भाजनं तस्य जातः। सीता अभियुक्त इदानीं दीर्घायुः अनया सौम्य दर्शनया भवतु। रामः सखि वासन्ति पश्य पश्य कान्तानुवृत्ति चातुर्यमपि शिक्षितं वश्येन लीलोत्खात मृणालकाण्डकवलच्छेदेषु सम्पादिता पुष्यत पुष्करवासितस्य पयसो गण्डूषसङ्क्रान्तय सेकः सीकरिणाकरेण विहितः कामं विरामे पुनः यत् स्नेहाद् नरालनालनलिनी पत्रात् पत्रं धृतम् यत् स्नेहाद् नरालनालनलिनी पत्रात् पत्रं धृतम्। सीता भगवत्तम से अयं तावदीदृशो जातः तौ पुनः न जानाम्येतावता कालेन कुशलवो कीदृशो संवृत्तावइति तमसा यादृशोऽयं तादृशो तावत् सीता ईदृशी अस्मि मंदभागिनी यस्या न केवलम् आर्यपुत्रविरहोऽपि तमसा भवितव्यते यमीदृशी सीता किं वा मया प्रसूतया येनैतादृशं मम पुत्रकयो ईषद्विरलधवल दशन कुड्मल उज्ज्वलम् अनुबद्ध मुग्धकाकली विहसितं नित्योज्ज्वलं मुखपुण्डरीक युगलं न परिचुम्बितम् आर्यपुत्रेण तमसा अस्तु देवता प्रसादात्। सीता भगवत्तम से एते नापत्य संस्मरणेनोच्छ्वसित प्रस्तुतस्तनी इदानीं वश्योः पितुः सन्निधानेन क्षणमात्रं संसारिणी संवृत्तास्मि तमसा किमत्रोच्यते प्रसवः खलु प्रकर्षपर्यन्तः स्नेहस्य परं चैतदन्योऽन्यसंश्लेषणं पित्रोः अन्तःकरणतत्त्वस्य दम्पत्योः स्नेहसंश्रयात् आनन्दग्रन्थिरेकोऽयमुपत्यमिति पठ्यते। वासन्ति इतोऽपि देवः पश्यतु अनुदिवसं वर्धयत्प्रिया ते यमचिरनिर्गतमुग्धलोलवरहं मणिमुकुटैवोच्छिखः कदम्बे मणिमुकुटैवोच्छिखः कदम्बे नदति शेषवधूसखः शिखण्डी अनुदिवसमवर्धयत्प्रिया ते यमचिरनिर्गतमुग्धलोलवरहं मणिमुकुट इवोच्छिखः कदम्बे नदति शेषवधूसखः शिखण्डी। सीता सकौतुक स्नेहाश्रम एष सः रामः मोदस्सु वत्सु वयम् अद्य वर्धामहे। सीता एवं भवतु। रामः भ्रमिसुकृतपुटान्तरमण्डलावृत्तिचक्षु प्रचलितचटुलभ्रूताण्डवैः मण्डयन्त्या करकिसलयतालैः मुग्धया नर्त्यमानं सुतमिव मनसा त्वां
वत्सले निस्मरामि। हन्त तिर्यञ्चोऽपि परिचयम् अनुरुन्धन्ते। कतिपय कुसुमोद्गमः कदम्बः प्रियतमया परिवर्धितोऽयमासीत्। सीताशास्त्रं सुष्ठु प्रत्यभिज्ञातमार्यपुत्रेण रामः स्मरति गिरिमयूर एष देव्याः स्वजन इवात्र यतः प्रमोदमेति वासन्ति। अत्र तावद् आसन परिग्रहं करोतु देवः एतद्देवस्याश्रमं राम उपविशति वासन्ति। निरन्ध्रबालकदलीवनमध्यवर्ती कान्ता सखस्य शयनीयशिलातलं ते। अत्र स्थिता तृणमदाद्वनगोचरेभ्यः सीता ततो हरिणकैः न विमुच्यते स्म। रामः इदं तावद् शक्यमेव द्रष्टुम् इत्यनन्तो रुदतु उपविशति। सीता सखि वासन्ति किं त्वया कर्तमार्यपुत्रस्य मम चैतद्दर्शयन्त्वा हाधिकाधिक स एवार्यपुत्रः तदेव पञ्चवटीवनं सयो प्रियसखी वासन्ति त एव विविध विश्रम्भ साक्षिणो गोदावरी काननोद्देशाः त एव जात निर्विशेषा मृगपक्षिणः पादपाश्च मम पुनर्मन्दभाग्यया मम पुनर्मन्दभाग्याया दृश्यमानमपि सर्वमेतन्नास्ति। ईदृशो जीवलोकस्य परिणामः संवृत्तः वासन्ति सखि सीते कथं न पश्यसि रामभद्रस्यावस्थां। नवकुवलयस्निग्धैरङ्गैः ददन्नयनोत्सवम् सततमपि न स्वेच्छादृश्यो नवो नव एव सः। विकलकर्णः पाण्डुच्छायः शुचापरिदुर्लभः कथमपि स इत्युन्नेत व्यवस्थतापि दृशो प्रियः। कथमपि स इति उन्नेत व्यस्तथापि दृशो प्रियः। सीता सखि पश्यामि तमसा पश्य प्रियं भूया। सीता हा देव एष मया विना अहम् अपि एतेन विनेति इति विनेति केन सम्भावितम् आसीत्। तन्मुहूर्तमात्रं जन्मान्तरादपि दुर्लभलब्धदर्शनं बाष्पसलिलान्तरेषु पश्यामि तावद् वत्सलं आर्यपुत्रम् इति पश्यन्ती स्थिता। तमसा परिष्वज्य सहस्रं विलुलितमतिपूरैः बाष्पमानन्दशोक प्रभवमवसृजन्ती पक्ष्मलोत्तान दीर्घा। स्नपयति हृदये संस्नेहनिस्यन्दिनी ते धवलमधुरमुग्धा दुग्धकुल्येव दृष्टिः। वासन्ति ददतु तरवः पुष्पैरर्धयं फलैश्च मधुश्च्युतः स्फुटितकमला मोदप्रायाः प्रमान्तु वनानीला। कलमविरलं रजतिकण्ठा क्वणन्तु शकुन्तयः। पुनरिदमयं देवो रामः स्वयं वनमागतः। सखि रामः एहि सखि वासन्ति नन्वितः स्थीयतां वासन्ति उपविश्य शास्त्रं। महाराज अपि कुशलं कुमारलक्ष्मणस्य। रामः अनाकर्णनम् अभिनीय
करकमलवितीर्णैरम्बुनिवारसस्पैः तरुषकुनिकुरङ्गान् मैथिलीयान् पुष्यत भवतीमम्बिकारः तेषु दृष्टेषु कोऽपि द्रवयुहृदयस्य प्रसवोदभेदयोग्यः। वासन्ती महाराज ननु पृच्छामि अपि कुशलं कुमारलक्ष्मणस्येति। रामः आत्मगतम् अये महाराजेति निष्प्रणय आमन्त्रणपदं सौमित्रिमातृके वाष्पस्खलिताक्षरः कुशलप्रश्नः तथा मन्ये विदितसीतावृत्तान्तेयमिति प्रकाशम् आह कुशलं कुमारलक्ष्मणस्य। वासन्ती रोदिति अयि देव किं परं दारुणः खल्वसि सीता सखि वासन्ति किं त्वमेवं वादिनी भवसि पूजार्हः सर्वस्यार्यपुत्रो विशेषतो मम प्रियसख्याः। वासन्ती त्वं जीवितं त्वमसि मे हृदयं द्वितीयं त्वं जीवितं त्वमसि मे हृदयं द्वितीयं त्वं कौमुदी नयनेऽमृतं त्वमङ्गे इत्यादिभिः प्रियसतैः अनुरुध्य मुग्धां तामेव शान्तमथवा किं तः परेण इति मुह्यति तमसा आस्थाने वाक्यनिर्वृत्तिमोहस्य रामः सखि समाश्वसिः समाश्वसिः। वासन्ती समाश्वस्य तत् किमिदम् अकार्यम् अनुष्ठितं देवेन सीता सखि। वासन्ती वीरं वीरं रामः लोको न मृत्स्यतीति। वासन्ती कस्य हेतोः रामः स एव जानाति किमपि तमसा चिराद उपालम्भः। वासन्ती अयि कठोर यशः किल ते प्रियं किं यशो ननु घोरमतः परं किं भवत विपिने हरिणीदृशः कथय नाथ कथं बत मन्यसे। सीता सखि वासन्ती त्वमेव दारुणा कठोरा च यौवं प्रलपन्तं प्रलापयसि तमसा प्रणय एवं व्याहरति शोकस्य रामः सखि किमत्र मन्तव्यं त्रस्तैकहायन कुरङ्गविलोलदृष्टैः तस्याः परिस्फुरितगर्भभरालसाया ज्योत्स्नामयीव मृदुबालमृणालकल्पा क्रव्यादभिरङ्गलतिका नियतं विलुप्ता। सीता आर्यपुत्र प्रिय घ्रिये ऐसा ध्रिये। रामः हा प्रिये जानकी क्वासि। सीता हाधिक अन्य इवार्यपुत्रः प्रमुक्तकण्ठं प्ररुदितो भवति तमसा वश्ये साम्प्रतिकमेवैतत् कर्तव्यानि खलु दुःखितैः दुःखनिर्वापणानि। पुरोत्पीडे तटाकस्य परिवाहः प्रतिक्रिया शोकक्षोभे च हृदयं प्रलापैः एव धार्यते। विशेषतो रामभद्रस्य बहुप्रकार कष्टो जीवलोकः इदं विश्वं पाल्यं विधिवदभियुक्तेन मनसा प्रिया शोको जीवं
कुसुममिव घरमोग्लपयति स्वयं कृत्वा त्यागम् विलपन विनोदोऽपि सुलभः स्वयं कृत्वा त्यागम् विलपन विनोदोऽप्यसुलभः तदद्यापि उच्छ्वासो भवति ननु लाभो हि रुदितं रामः कष्टं भोः कष्टं दलति हृदयं शोकोद्वेगात् द्विधा तु न भिद्यते दलति हृदयं शोकोद्वेगात् द्विधा तु न भिद्यते वहति विकलः कायो मोहं न मुञ्चति चेतनां ज्वलयति तनुम् अन्तर्दाह करोति न भस्मसात् प्रहरति विधि मर्मच्छेदि न कृन्तति जीवितं रामः हे भगवन्तः पौरजानपदा न किल भवतां देव्या अस्थानं गृहे विमतं ततः तृणमिव वने शून्ये त्यक्ता न चापि अनुशोचिता चिरपरिचितास्ते ते भवास्तथा द्रवयन्ति माम् इदं शरणैर्यद्यस्माभिः प्रसीदत रुदते वासन्ति स्वगतम् अतिगम्भीरम् आपूर्णं मन्युभारस्य प्रकाशं देव अतिक्रान्ते धैर्यम् अवलम्ब्यतां रामः किमुच्यते धैर्यमिति देव्या शून्यस्य जगतो 12 परिवत्सरः प्रनष्टमिव नामपि न च रामो न जीवति सीता अपहरां च मोहितेव एतैः आर्यपुत्रस्य प्रियवचनैः तं सा एवमेव वस्ये नयताः प्रीतमा वाचा स्नेहाद्राः शोकदारुणाः एतास्ता मधुनोधारा स्योत्यन्ति सविशाः त्वयि रामः अयि वासन्ति मया खलु यथा तिरश्चिन्मलात् शल्यं प्रत्युक्तमन्तः सविशश्च दन्तः तथैव तीव्रो हृदि शोकशङ्कमर्माणि कृन्तन्नपि किं न सोढः सीता एवमपि मन्दभागिन्यहं या पुनरायासकारिणी आर्यपुत्रस्य रामः एवम् अतिगूढस्तम्भितान्तःकरणस्यापि मम संस्तुतवस्तुदर्शनात् अध्यायामावेगः तथा हि बेलोल्लोलचुबितकर्णोज्जम्भणस्तम्भनार्थ यो यत्नः कथमपि समाधीयते तं तमन्तः भित्त्वा प्रसरति बलात् कोऽपि चेतो विकारः तो यस्येवा प्रतिहतरयः सैकतं सेतुमोघः सीता आर्यपुत्रस्य तेन आर्यपुत्रस्य एतेन दुर्वाह
दारुण आरंभेण दुख संयोगेन परिमुषित निज दुखम प्रमुक्त जीवितम मे हृदय स्फुटति वासंति स्वगतम कष्टमति आसक्तो देवः तदा क्षिपामि तावत् प्रकाशम चिर परिचिता निदानीं जनस्थान भगवान भागानवलोकेन लोकनेन मानयतु देवा जनस्थान भागान अवलोकनेन मानयतु देवा रामः एवमस्तु इति उत्थाय परिक्रामति सीता संदीपन एव दुःखस्य प्रियसख्या विनोदनोपाय इति तर्कयामि वासन्ति देव अस्मिन्नेव लतागृहे त्वं भवः तन्मार्गदत्ते क्षणः साहंसैः कृतकौतुकाचिरं भूदगोदावरी सैकते आयान्त्या परिदुर्मनायितमिव त्वां वीक्ष्य कातरयादरविन्दकुड्मलनिभो मुग्ध प्रणमाञ्जलि सीता दारुणासि वासन्ति दारुणासि या एतैः हृदयाम अमोदघटितशल्यसङ्घटनैः पुनः पुनरपि मां मन्दभागिनी मार्यपुत्रं च स्मरयसि रामः अयि चण्डी जानकी इतस्ततो दृश्यसि इव नानुकम्पसे हा हा देवी स्फुटति हृदयं ध्वंसते देहबन्ध शून्यं मन्ये जगद्विरल ज्वालमन्तर्ज्वलामि सीदनन्दे तमसि विदुरो मज्जतीवान्तरात्मा विश्वं मोहः स्थगयति कथं मन्दभाग्यः करोमि इति मूर्छति सीता हाधिक पुनरमूढार्यपुत्र वासन्ति देव समाश्वसी सीता आर्यपुत्र मां मंदभागिनीम उद्दिश्य सकल जीवलोक मांगलिक जन्म लाभस्य ते वारं वारं संशयित जीवित दारुणो दशा परिणाम इति हा हतास्मि इति मूर्छति तमसा वश्ये समाश्वसी पुनस्ते पाणिस्पर्शो रामभद्रस्य जीवनोपायः वासन्ति कथमद्यापि नोच्छुवसति हा प्रिय सखि सीते क्वासि संभावयात्मनो जीवतेश्वरं सीता ससंभ्रम उपसृत्य हृदि ललाटे च स्पृशति वासन्ति दिष्टया प्रत्यापन्न चेतनो रामभद्रः रामः आलिम्पन्नमृतमयी प्रलेपे अंतर्वा बहिरपि वा शरीरधातून् संस्पर्शः पुनरपि जीवयन् कस्मात् आनन्दात् परमिवादधाति मोहम् सानन्दं निमीलिताक्षेव सखि वासन्ति दिष्टया वर्धते वासन्ति देव कथमिव श्रामा सखि किमन्यत् पुनरप्राप्ता जानकी वासन्ति अयि देव रामभद्रः क्व सा रामः स्पर्श सुखम अभिनीय पश्यन्नन्वियं पुरतैव वासन्ति अयि देव रामभद्र किमिति मर्मच्छेद दारुणैः हत प्रलापैः प्रिय सखी विपत्ति दुख दग्धमापि मां पुनर्मन्दभाग्यां दहसि सीता अपसर्तुमिच्छामि एष पुनः चिर प्रणय संभार सौम्यशीलेन आर्यपुत्र स्पर्शेन दीर्घदारुणमपि झटिति संतापमुल्लाघयता वज्रलेपोपनद्ध इव पर्यस्त व्यापार आसंजित एव मे गृहस्थः रामः सखि कुतः प्रलापः गृहीतो यः पूर्व प्रणय विधो कंकणधरः
सुधासूते पादैरमृतशिशिरैः परिचितः गृहीतो यः पूर्वपरिणय विधौ कंकणधरः सुधासूतैः पादैरमृतशिशिरैः यः परिचितः सीतार्यपुत्र स एवेदानीमसि त्वं रामः स एवायं तस्यास्त स एवायं तस्यास्तदितरको स एवायं तस्यास्तदितरकरोपम्यसुभगो मया लब्धः पाणिः ललितलवलीकन्दलनिभः इति गृह्णाति सीता हाधिक आर्यपुत्र स्पर्श मोहितायाः प्रमादो में संवृत्तः रामः सखि वासन्ति आनन्दमीलितः प्रिया स्पर्श साधुसेन परवानस्मि तत्त्वमपि धारय मां वासन्ति कष्टमुन्मादेव सीता संभ्रमं हस्तमाक्षिप्य आपसर्पति रामः हाधिक प्रमादः करपल्लवः स तस्याः सहसयो जडो जडात् परिभ्रष्टः प्रकम्पिनः प्रकम्पीकरान्मं स्विद्दतः स्विद्दन् सीता हाधिक अद्यापि अनुबद्ध बहुगुणमानवेदनं न संस्थापयाम्यात्मानं तमसा सस्नेह कौतुकं कंपितं निर्वण्य सस्नेह कौतुक स्मितं निर्वण्य सस्वेद रोमांचित कंपितांगी जाता प्रियस्पर्श सुखेन वत्सा मरुन्नमांभ परिधूत सिक्ता कदम्बयष्टि स्फुटकोरकेव सीता स्वगतम् अवसेनयितेनात्मना लज्जापितास्मि भगवत्या तमसया किमिति किलेशय मनसते एष परित्यागे सोऽभिसिंहयति रामः सर्वतो लोक्यः कथं नाह त्वेव ननु अकरुणे वैदेही सीता अकरुणास्मि एवं विधं त्वां पश्यन्तेव जीवामि रामः क्वासि प्रिये देवि प्रसीद न मामेवं विधं परित्यक्तुमर्हसि सीता अय्यार्यपुत्र विप्रतिमिव वासन्ति देव प्रसीद स्वेनयो लोकोत्तरेण धैर्येण सस्तंभयाति भूमिं गतम् आत्मानं कुत्र मे प्रियसखी रामः व्यक्तं नास्त्येव कथमन्यथा वासन्त्या तां न पश्येत् अपि खलु स्वप्ने एष स्यात् न चास्मि सुप्तः कुतो रामस्य निद्रा सर्वथापि स एवैष भगवान् अनेकवार परिकल्पितो विप्रलम्भः पुनरनुबध्नाति मां सीता मयि दारुणया विप्रलब्धारिपुत्रः वासन्ति देव पश्य पौलस्तस्य जटायुषा विघटितः कार्षाणयसोऽयं रथः ते चैते पुरतः पिशाचवदना कंकालशेषाः खरा खड्गच्छिन्नजटायुपच्छतिरितः सीतां चलन्तीं वः तन्तः व्यापृतविद्युदम्बुदैव द्यामभ्युदस्थादरिः सीता सभयम् आर्यपुत्र तातो व्यापाद्यते तस्मात् परित्रायस्व अहमपि अप्रिये रामः सवेगमुत्थाय आह पाप तात प्राण सीतापहारिन् लंकापते क्व यास्यसि वासन्ति अयि देव राक्षस कुल प्रलय धूमकेतो किमद्यापि ते मनु विषयः सीता अहो उद्भ्रान्तास्मि राम अन्य एवायमधुना विपर्ययो वर्तते उपायानां भावाद् विरत विनोद व्यतिकरैः
विम विमदैः वारणां जगति जानि जनितात्य अद्भुत रस। विमदैः वीराणां जगति जनितात्य अद्भुत रस। वियोगो मुग्धाच्छा सखलु रिपुघातावधिभू कटुस्तूष्णीं सज्जो निरवधिरयं तु प्रविलयः। कटुस्तूष्णीं सहयो निरवधिरयं तु प्रविलयः। सीता निरवधिरितिहा हतास्मि मन्दभागिनी रामः कष्टं भो व्यर्थं यत्र कपीन्द्र सख्यमपि मे वीर्यं हरिणां वृथा। प्रज्ञा जाम्बवतो न यत्र न गतिः पुत्रस्य बाह्योरपि मार्गं यत्र न विश्वकर्मतनयः कर्तुं नलोऽपि क्षमा। सौमित्रेऽपि पत्रिणां विषये तत्र प्रिये क्वासि मे। सीता बहुमानितास्मि पूर्वविरहे रामः सखिवा सन्ति दुःखाययो सुहृदामिदानीं रामदर्शनं कियच्चिरं त्वां रोदिष्यामि तदनुजानीहि मां गमनाय। सीता सौद्वेगमोहं तं सामाश्लिष्य हा भगवत्तं से गच्छति इदानीम् आर्यपुत्रः किं करोमि इति मूर्छत् तं सा वत्से जानकी समाश्वसि विधि तवानुकूलो भविष्यति तदायुष्मतो कुशलवयोः वर्षाद्विमङ्गलानि सम्पादयितुं भागीरथी पदान्तिकमेव गच्छावः। सीता भगवत् प्रसीद क्षणमात्रमपि दुर्लभदर्शनं जनं पश्यामि। रामः अस्ति च इदानीम् अश्वमेधसहधर्मचारिणी मे। सीता साक्षेपम् आर्यपुत्रका वासन्ति परिणीतमपि किं रामः नहि हिरण्मयी सीता प्रतिकृति। सीता सौच्छवासाश्रम आर्यपुत्र इदानीमसि त्वम् अहो उत्खातितम् इदानीं मे परित्यागशल्यम् आर्यपुत्रेण। रामः तत्रापि तावद् चक्षुः विनोदयामि। सीता धन्या खलु सा एवम् आर्यपुत्रेण बहुमन्यते। एवम् आर्यपुत्रः विनोदयन्त्या आशाबन्धनं खलु जाता जीवलोकस्य। तं सा सस्मितस्नेहार्द्रं परिसुवज्य अविवस्य एवमात्मा स्तूयते। सीता सलज्जं परिहसितास्मि भगवत्या वासन्ति महानयं व्यतिकरो अस्माकं प्रसादः। गमनं प्रति यथा कार्यहानिनः भवत् तथा कार्यं राम। तथास्तु सीता प्रतिकूलेदानीं मे वासन्ति संवृत्ता तं सा वत्से एहि गच्छावः। सीता एवं कुर्वः तं सा कथं वा गम्यते यस्याः तव प्रत्युक्तस्येव दयिते तृष्णादीर्घस्य चक्षुषः मर्मच्छेदोपमैः यत्नैः सन्निकर्षो निरुध्यते। मर्मच्छेदोपमैः यत्नैः सन्निकर्षो निरुध्यते। सीता नमः सुकृतपूर्णजनदर्शनीयाभ्याम् आर्यपुत्रचरणकमलाभ्याम् इति मूर्छत् तं सा वत्से समाश्वसि। सीता आश्वस्य कियच्चिरं वा मेघान्तरेण पूर्णचन्द्रदर्शनं तं सा अहो संविधानकम् एको रसः करुणेव निमित्तभेदात् भिन्नः पृथक् पृथक्ैव श्रयते विवर्तान्। आवर्तबुद्बुदतरङ्गमयान् विकारान् अम्भो यथा सलिलमेव हि तत्समस्तं। रामः अभिमान राज इतः ततः सर्वे उत्तिष्ठन्ति तं सा वासन्त्यो। सीता रामो प्रति अवनियमर सिन्धु सार्धम् असमाद्विधाभिः
अवनि अमर सिंधु सार्धम अस्माद्विधाभि सच कुलपति आद्य छंदसाम यः प्रयोक्ता सच मुनिरनुयातारुन्धति को वसिष्ठ तव वितरतु भद्रं भूयसे मंगलाय इति निष्क्रांता सर्वे। इति श्री भवभूति विरचित उत्तर रामचरिते छाया नाम तृतीयो अंकः समाप्तः। अगली वीडियो में फिर मिलेंगे। नमः संस्कृताय।